शान्त्यध्यायः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागो जहासहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुः हृदयस्य मनसो वापि प्रेणं बृहस्पतिरमेतद्दधातु शन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो जो नः प्रचोदयात् कयानश्चित्र आभुवदूती सदा वृधः सखा कया शचिष्ठया वृता कस्त्वा सत्यो मदानं मगौंहिष्ठो मत्सदन्धसः दृढाचिदारुजे वसो अभीखुणः सखीनामविता जरित्रेणम् शतं भवास्यूतिः मया त्वन्न ऊत्याभिप्रमन्दसे व्रखन्न मया स्तोत्रेभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शञ्चतुष्पदे शन्नो मित्रः संवरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतागुंशन्नस्तपतु सूर्यः शन्नः कनिकदेवः पर्जन्यो अभिवर्घतो अहानिशं भवन्तु नः षड्गौ रात्रिः प्रतिधीयतं मां शन्न इन्द्राग्नि भवता भवोभिः शन्न इन्द्रा वरुणा रातहव्या शन्न इन्द्रा पूखणा वाजसा पौषमिन्द्रा सोमा सुविता यशञ्जोः शन्नो देवीरविष्टय आपो भवन्तु पीतये शञ्जो रविश्रवन्तु नः स्यो न पृथिविनो भवान् यक्षरा निवेशनि तृच्छानः शर्म सप्रथाः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते ह नः उशतीरिव मातरः तस्मा अरङ्गमामवो जस्य क्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगौ शान्तिः पृथिवी शान्तिरापः शान्तिरौघदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तेः सर्वगौ शान्तेः शान्तिरेव शान्तेः सामा शान्तिरेधि द्रेते द्रेगुंह मा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्षन्तं मा मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्षामहे द्रेते द्रेगुंह मा योक्ते सन्द्रशि जीव्या संयोक्ते सन्द्रशि जीव्या सम् नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्चिखे अन्यांस्ते अस्मत्तपन्तु हेतयः आवको अस्मव्यको शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु जतः सा समीहसे
जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयान्नः पशुभ्यः सुमित्रिया न आप ओखदयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टिजं च वयं विद्मः तच्चक्षुदेव हितं पुरस्ताच्चुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतग्नो शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः ॐ तत्सत्।